श्री पंचदेवता स्तोत्रम् गणेश विष्णु सूर्येश दुर्गाख्यं देवपञ्चकम् वन्दे विशुद्धमनसा जनसायुज्यदायकम् एकरूपान् भिन्नमूर्तिन् पञ्चदेवान् नमस्कृतान् वन्दे विशुद्धभाविनी साम्बेनैकरदाच्युतान् कल्याणदायिनो देवान् नमस्कार्यान् महौजसः विष्णु शम्भु शिवा सूर्यं गणेशाख्यान् नमाम्यहम् एकात्मनो भिन्नरूपान् लोकरक्षण तत्परान् शिव विष्णु शिवा सूर्य हेरम्बान् प्रणमाम्यहम् दिव्यरूपानेकरूपान् नानारूपान् नमस्कृतान् शिवा शङ्कर हेरम्ब विष्णुसूर्यान् नमाम्यहम् नित्यानन्दसन्दोह दायिनो दीनपालकान् शिवाच्युतगणेशेन दुर्गाख्यान् नौम्यहं सुरान् कमनीयतनुं देवान् शिवावश्यान् कृपावतः शङ्करेण शिवा विष्णु गणेशाख्यान् नमाम्यहम् सूर्या विष्णु शिवा शम्भु विघ्नराजाभिधानसुरान् एकरूपान् सदा वन्दे सुखसन्दोह सिद्धये हरौ हरे तीक्ष्णकरे गणेशे भक्तिन भेदो जगदादिहेतुस् अधः पतन्त्रे सुविदां दधाना भासान्त एवं यतयोच्युताश्रमाः